श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः अत्र युष्माकं पुरतः अस्ति। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। एतस्य पदच्छेदः एवं भवेत्। शङ्करं शङ्कराचार्यं शङ्कर आचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः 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 पुनः। अन्वयं पश्यामः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ भगवन्तौ पुनः पुनः वन्दे। एतस्य अयमर्थः विद्यते। अहं नमामि। कं नमामि? शङ्कराचार्यं नमामि, शङ्करं नमामि, बादरायणं नमामि, केशवं नमामि। अत्र शङ्कराचार्यः शिवस्य अवताररूपेण जन्म प्राप्तवान् इति प्रतीतिः विद्यते। एवमेव साक्षात् भगवान् नारायणः एव वेदव्यासरूपेण जन्म प्राप्तवान् इत्यपि कथयन्ति। एवम् एतौ द्वौ महान्तौ बहूपकारं कृतवन्तौ। श्रीमच्छङ्कराचार्यः सूत्रभाष्यं कृतवान्, येन वयं बहुधा उपकृतवन्तः। सूत्रं कृतवान् अस्ति महान् वेदव्यासमहर्षिः। सः भगवान् विष्णुः एव। श्रीमच्छङ्कराचार्यः साक्षात् शङ्करस्य अवतारपुरुषः एव विद्यते। एतौ द्वौ भगवत्स्वरूपिणौ। एकः सूत्रं कृतवान्, ब्रह्मसूत्रं रचितवान्, अन्यः च सूत्रस्य भाष्यं कृतवान्। एवम् एतौ द्वौ अपि अस्मान् बहुधा उपकृतवन्तौ। तौ साक्षात् भगवत्स्वरूपिणौ। तौ अहं पुनः पुनः नमामि। अयमर्थः। अयं श्लोकः अनुष्टुप् छन्दसि विद्यते। पुनरेकवारं गायामः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। एतस्य अभ्यासं कुर्वन्तु। अग्रिमं श्लोकं स्वीकृत्य पुनः आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु। धन्यवादः।